गर्गसंहितान्तर्गतं श्रीकृष्णसहस्रनामस्तोत्रम्। गर्ग उवाच अथोग्रसेनो नृपतिः पुत्रस्याशां विसृज्य च व्यासं पप्रच्छ सन्देहं ज्ञात्वा विश्वं मनोमयम्। उग्रसेन उवाच ब्रह्मन् केन प्रकारेण हित्वा च जगतः सुखम् भजेत् कृष्णं परं ब्रह्म तन्मे व्याख्यातुमर्हसि। व्यास उवाच त्वदग्रे कथयिष्यामि सत्यं हितकरं वचः। उग्रसेन महाराज शृणुष्वैकाग्रमानसः। सेवनं कुरु राजेन्द्र राधा श्रीकृष्णयोः परम् नित्यं सहस्रनामाभ्यामुभयोर्भक्तितः किलः। सहस्रनाम राधाया विधिर्जानाति भूपते शङ्करो नारदश्चैव केचिद्वै चास्मदादयः। उग्रसेन उवाच राधिका नाम साहस्रं नारदाच्च पुरा श्रुतम् एकान्ते दिव्यशिबिरे कुरुक्षेत्रे रविग्रहे न श्रुतं नाम साहस्रं कृष्णस्याक्लिष्टकर्मणः। वद तन्मे च कृपया येन श्रेयोऽहमाप्नुयाम्। गर्ग उवाच श्रुत्वोग्रसेन वचनं वेदव्यासो महामुनिः प्रशस्यतं प्रीतमनाः प्राह कृष्णं विलोकयन्। व्यास उवाच शृणु राजन् प्रवक्ष्यामि सहस्रं नाम सुन्दरम् पुरा स्वधाम्नि राधायै कृष्णेनानेन निर्मितम्। श्रीभगवानुवाच इदं रहस्यं किल गोपनीयं दत्ते च हानिः सततं भवेद्धि। मोक्षप्रदं सर्वसुखप्रदं शं परं परार्थं पुरुषार्थदं च। रूपं च मे कृष्ण सहस्रनाम पठेत्तु मद्रूप इव प्रसिद्धः। दातव्यमेवं न शठाय कुत्र न दाम्भिकायोपदिशेत् कदापि। दातव्यमेवं करुणावृताय गुर्वङ्घ्रिभक्तिप्रपरायणाय श्रीकृष्णभक्ताय सतां पराय तथा मदक्रोधविवर्जिताय। ॐ अस्य श्रीकृष्णसहस्रनामस्तोत्रमन्त्रस्य नारायण ऋषिः भुजङ्गप्रयातं छन्दः श्रीकृष्णचन्द्रो देवता वासुदेवो बीजम् श्रीराधा शक्तिः मन्मथः कीलकम्। श्रीपूर्णब्रह्म कृष्णचन्द्र भक्तिजन्म फलप्राप्तये जपे विनियोगः। अथ ध्यानम् शिखिमुकुटविशेषं नीलपद्माङ्गदेशं विधुमुखकृतकेशं कौस्तुभापीतवेशं मधुररवकलेशं शं भजे भ्रातृशेषं व्रजजनवनितेशं माधवं राधिकेशम् इति ध्यानम्। ॐ हरिर्देवकीनन्दनः कंसहन्ता परात्मा च पीताम्बरः पूर्णदेवः रमेशस्तु कृष्णः परेशः पुराणः सुरेशोच्युतो वासुदेवश्च देवः। धराभारहर्ता कृतिराधिकेशः परो भूवरो दिव्यगोलोकनाथः सुदाम्नस्तथा राधिका शापहेतुर्घृणीमानिनी मानदो दिव्यलोकः। लसद्गोपवेशो ह्यजो राधिकात्मा चलत्कुण्डलः कुन्तलीकुन्तलस्रक् रथस्थः कदा राधया दिव्यरत्नः सुधासौधभूचारणो दिव्यवासाः। कदा वृन्दकारण्यचारी स्वलोके महारत्नसिंहासनस्थः प्रशान्तः
महाहंसभैश्चामरैर्वीज्यमानश्चलच्छत्रमुक्तावली शोभमानः सुखी कोटिकन्दर्पलीलाभिरामः क्वणन्नूपुरालङ्कृताङ्घ्रिः शुभाङ्घ्रिः सुजानुश्चरम्भाशुभोरुः कृशाङ्गः प्रतापी भुषुण्डासुदोर्दण्डखण्डः जपापुष्पहस्तश्च शातोदर श्रीर्महापद्मवक्षस्थलश्चन्द्रहासः लसत्कुन्ददन्तश्च बिम्बाधर श्रीः शरत्पद्मनेत्रः किरीटोज्ज्वलाभः सखीकोटिभिर्वर्तमानो निकुञ्जे प्रियाराधया राससक्तो नवाङ्गः धरा ब्रह्मरुद्रादिभिः प्रार्थितः सद्धराभारदूरीकृतार्थम् प्रजातः यदुर्देवकी सौख्यदो बन्धनच्छित् सशेषो विभुर्योगमायी च विष्णुः व्रजे नन्दपुत्रो यशोदासुताख्यो महासौख्यदो बालरूपः शुभाङ्गः तथा पूतना मोक्षदः श्यामरूपो दयालुस्त्वनो भञ्जनः पल्लवाङ्घ्रिः तृणावर्तसंहारकारी च गोपो यशोदा यशो विश्वरूपप्रदर्शी तथा गर्गदिष्टश्च भाग्योदयः श्रीः लसद्बालकेलिः स रामः सुवाचः वणन्नूपुरैः शब्दयुग्रिङ्गमाणस्तथा जानुहस्तैर्व्रजेशाङ्गणे वा दधिसृक् हैय्यङ्गवीदुग्धभोक्ता दधिस्ते यकृद्दुग्धभुग्भाण्डभेत्ता मृदम् भुक्तवान् गोपजो विश्वरूपः प्रचण्डाशु चण्डप्रभामण्डिताङ्गः यशोदाकरैर्वर्धनम् प्राप्त आद्यो मणिग्रीवमुक्तिप्रदो दामबद्धः कदा नृत्यमानो व्रजे गोपिकाभिः कदा नन्दसन्नन्दकैर्लाल्यमानः कदा गोपनन्दाङ्क गोपालरूपी कलिन्दाङ्गजाकूल गोवर्तमानः घनैर्मारुतैश्छन्न भाण्डीरदेशे गृहीतो वरो राधयानन्दहस्तात् निकुञ्जे च गोलोकलोकागतेऽपि महारत्नसङ्घैः कदम्बावृतेऽपि तदा ब्राह्मणा राधिका सद्विवाहे प्रतिष्ठाम् गतः पूजितः साममन्त्रैः रसीरासयुग्मालतीनाम् वनेऽपि प्रियाराधया राधितार्थो रमेशः धरानाथ आनन्ददः श्रीनिकेतो वनेशो धनी सुन्दरो गोपिकेशः कदा राधया प्रापितो नन्दगेहे यशोदा करैर्लालितो मन्दहासः भयी क्वापि वृन्दारकारण्यवासी महामन्दिरे वासकृद्देव पूज्यः वने वत्सचारी महावत्सहारी बकारिः सुरैः पूजितो घारिनामा वने वत्सकृद्गोपवेशः कदा ब्रह्मणा संस्तुतः पद्मनाभः विहारी तथा तालभुग्धेनुकारिः सदा रक्षको गोविषार्थि प्रणाशी कलिन्दाङ्गजाकूलगः कालियस्य दमी नृत्यकारी फणेष्व प्रसिद्धः सलीलः शमी ज्ञानदः कामपूरस्तथा गोपयुग्गोप आनन्दकारी स्थिरीह्यग्निभुक्पालको बाललीलः सुरागश्च वंशीधरः पुष्पशीलः प्रलम्ब प्रभानाशको गौरवर्णो बलो रोहिणीजश्च रामश्च शेषः बली पद्मनेत्रश्च कृष्णाग्रजश्च धरेशः फणीशस्तु नीलाम्बराभः महासौख्यदो ह्यग्निहारो व्रजेशः शरद्ग्रीष्म वर्षाकरः कृष्णवर्णः व्रजे गोपिका पूजितश्चीरहर्ता कदम्बे स्थितश्चीरदः सुन्दरीशः क्षुधानाशकृद्यज्ञपत्नी मनःसृक् कृपाकारकः केलिकर्ता वनीशः व्रजे शक्रयागप्रणाशी मिताशी शुनासीरमोहप्रदो बालरूपी
गिरेः पूजको नन्दपुत्रो ह्यगध्रः कृपाकृच्छ गोवर्धनोद्धारि नामा तथा वातवर्षा हरो रक्षकश्च व्रजाधीश गोपाङ्गनाशङ्कितः सन् अगेन्द्रोपरिः शक्रपूज्यः स्तुतः प्राङ्मृषा शिक्षको देव गोविन्द नामा व्रजाधीश रक्षाकरः पाशिपूज्यो नुजैर्गोपजैर्दिव्य वैकुण्ठदर्शी चलच्चारुवंशी क्वणः कामिनीशो व्रजे कामिनी मोहदः कामरूपः रसाक्तो रसीरासकृद्राधिकेशो महामोहदो मालिनी मानहारी विहारी वरो मानहृद्राधिकाङ्गो धराद्वीपकः खण्डचारी वनस्थः प्रियो ह्यष्टवक्रर्षि द्रष्टा सराधो महामोक्षदः पद्महारी प्रियार्थः वटस्थः सुरश्चन्दनाक्तः प्रसक्तो व्रजम् ह्यागतो राधया मोहिनीषु महामोहकृद्गोपिका गीतकीर्ति रसस्थः पटी दुःखिता कामिनीशः वने गोपिका त्यागकृत्पादचिह्न प्रदर्शी कलाकारकः काममोही वशी गोपिका मध्यगः पेशवाचः प्रिया प्रीतिकृद्रास रक्तः कलेशः रसारक्तचित्तो ह्यनन्तः स्वरूपः स्रजा संवृतो वल्लभी मध्य संस्थः सुबाहुः सुपादः सुवेशः सुकेशो व्रजेशः सखा वल्लभेशः सुदेशः वणत्किङ्किणी जालभृन्नूपुराढ्यो लसत्कङ्कणो ह्यङ्गदीहारभारः किरीटी चलत्कुण्डलश्चाङ्गुलीयः स्फुरत्कौस्तुभो मालती मण्डिताङ्गः महानृत्यकृद्रासरङ्गः कलाढ्यश्चलद्धारभो भामिनी नृत्ययुक्तः कलिन्दाङ्गजाकेलिकृत्कुङ्कुमश्रीः सुरैर्नायिका नायकैर्गीयमानः सुखाढ्यस्तु राधापतिः पूर्णबोधः कटाक्षस्मितीवल्गितभ्रूविलासः सुरम्यो लिभिः कुन्तलालोलकेशः स्फुरद्बर्हकुन्दः स्रजाचारुवेषः महासर्पतो नन्दरक्षापराङ्घ्रिः सदा मोक्षदः शङ्खचूडप्रणाशी प्रजारक्षको गोपिका गीयमानः ककुद्मि प्रणाश प्रयासः सुरेद्यः कलिः क्रोधकृत्कंस मन्त्रोपदेष्टा तथा क्रूर मन्त्रोपदेशी सुरार्थः बलीकेशिहा पुष्पवर्षो मलश्रीस्तथा नारदाद्दर्शितो व्योमहन्ता तथा क्रूरसेवाः परः सर्वदर्शी व्रजे गोपिका मोहदः कूलवर्ती सती राधिका बोधदः स्वप्नकर्ता विलासी महामोहनाशी स्वबोधः व्रजे शापतस्त्यक्त राधा सकाशो महामोहदा वाग्निदग्धापतिश्च सखी बन्धनान्मोहिता क्रूर आरात् सखी कङ्कणैस्ताडिता क्रूररक्षी रथस्थो व्रजे राधया कृष्णचन्द्रः सुगुप्तो गमी गोपकैश्चारुलीलः जले क्रूर संदर्शितो दिव्यरूपो दिदृक्षुः पुरी मोहिनी चित्तमोही तथा रङ्गकार प्रणाशी सुवस्त्रः स्रजीवायक प्रीतिकृन्मालिपूज्यः महाकीर्तिदश्चापि कुब्जा विनोदी स्फुरच्चण्डकोदण्डरुग्ण प्रचण्डः भटार्तिप्रदः कंस दुःस्वप्नकारी महामल्लवेषः करीन्द्र प्रहारी महामात्यः रङ्गभूमि प्रवेशी रसाढ्यो यशः सृग्बली वाक्पटुश्रीः महामल्लः युद्धकृत्स्त्रीवचोर्थी धरानायकः कंसहन्ता यदुप्राक् सदा पूजितो ह्युग्रसेनः प्रसिद्धो धराराज्यदो यादवैर्मण्डिताङ्गः गुरोः पुत्रदो ब्रह्मविद्ब्रह्मपाठी महाशङ्खः दण्डधृत्पूज्य एव व्रजे शुद्धव प्रेषितो गोपमोही यशोदा घृणी गोपिका ज्ञानदेशी
सदा स्नेहकृत्कुब्जया पूजिताङ्ग्रस्तथा क्रूरगेहङ्गमी मन्त्रवेत्ता तथा पाण्डव प्रेषिता क्रूर एव सुखी सर्वदर्शी नृपानन्दकारी महाक्षौहिणी जरासन्धमानी नृपो द्वारकाकारको मोक्षकर्ता రణీ సార్వభౌమస్తుతో జ్ఞానదాతా జరాసంధ సంకల్ప క్రుద్ధావదంఘ్రిః నగాదుత్పతద్వార్థికా మధ్యవర్తి తథా రేవతీ భూషణస్తాలచిహ్నః యదూ రుక్మిణీహారకశ్చైద్య వేద్యస్తథా రుక్మి రూప ప్రణాశీ సుఖాశీ అనంతశ్చ మారశ్చ కార్ష్ణిశ్చ కామో మనోజస్తథా శంబరారీరతీశః రథీ మన్మథో మీనకేతుః శరీచ స్మరో దర్పకో మానః పంచబాణః ప్రియః సత్యభామాపతిర్యాదవేషోऽథ సత్రాజిత ప్రేమపూరః ప్రహాసః మహారత్నదో జాంబవద్యుద్ధకారీ మహాచక్ర దృగ్ఖడ్గ దృగ్రామ సంధిః విహారస్థితః పాండవ ప్రేమకారీ కలిందాంగజామోహనః ఖాండవార్థీ సఖా ఫాల్గుణ ప్రీతి కృన్నగ్రకర్తా తథా మిత్ర విందాపతిః క్రీడనార్థీ నృప ప్రేమ కృద్గోజితః సప్త రూపోऽథ సత్యాపతిః పారిబర్హీయథేష్టః నృపైః సంవృతశ్చాపి భద్రాపతిస్తు విలాసీ మధోర్మానినీశో జనేశః శునాసీరమోహావృతః సత్సభార్యః సతారోక్ష్య మురారిః పురీ సంఘభేత్తా సువీరః శిరః ఖండనో దైత్యనాశీ శరీభౌ మహాచండవేగః ప్రవీరః ధరా సంస్తుతః కుండలఛత్రహర్తా మహారత్నయుగ్రాజ కన్యాభిరామః శచీపూజితః శక్రజిన్మానహర్తా తథా పారిజాతాపహారీ రమేశః గృహీ చామరైః శోభితో భీష్మకన్యా పతిర్హాస్య కృన్మానినీమానకారీ తథా రుక్మిణీ వాక్పటుః ప్రేమగేహః సతీ మోహనః కామదేవా పరశ్రీః సుదేష్ణః సుచారుస్తథా చారుదేష్ణో పరశ్చారుదేహో బలీ చారుగుప్తః సుతీ భద్రచారుస్తథా చారుచంద్రో విచారుశ్చ చారూరథీ పుత్రరూపః సుభానుః ప్రభానుస్తథా చంద్రభానుర్బృహద్భానురేవాష్టభానుశ్చ సాంబః సుమిత్రః క్రతుశ్చిత్రకేతుస్తు వీరో శ్వసేనో వృషశ్చిత్రగుశ్చంద్రబింబః విశంకుర్వసుశ్చ శ్రుతో భద్ర ఏకః సుబాహుర్వృషః పూర్ణమాసస్తు సోమః వరః శాంతిరేవ ప్రఘోషోऽథ సింహో బలో హ్యూర్ధ గోవర్ధనోన్నాద ఏవ మహాశోవృకః పావనో వహ్నిమిత్రః క్షుధిర్హర్షకశ్చానిలో మిత్రజిచ్చ సుభద్రో జయః సత్యకో వామ ఆయుర్యదుః కోటిశః పుత్ర పౌత్ర ప్రసిద్ధః హలీదండ ధృగ్రుక్మిహాచానిరుద్ధస్తథా రాజభిర్హాస్య గోద్యూతకర్తా మధుర్బ్రహ్మసూర్బాణపుత్రీపతిశ్చ మహాసుందరః కామపుత్రో బలీశः మహాదైత్య సంగ్రామ కృద్యాదవేశః పురీభంజనో భూత సంత్రాసకారీ మృధీ రుద్రజిద్రుద్ర మోహీ మృధార్థీ తథా స్కందజిత్కూపకర్ణ ప్రహారీ ధనుర్భంజనో బాణమాన ప్రహారీ జ్వరోత్పత్తి కృత్సంస్తుతస్తు జ్వరేణ భుజాచ్ఛేద కృద్బాణ సంత్రాసకర్తా మృడ ప్రస్తుతో యుద్ధ కృద్భూమి భర్తా నృగం ముక్తిదో జ్ఞానదో యాదవానాం రథస్థో వ్రజ ప్రేమపో గోపముఖ్యః మహాసుందరీ క్రీడితః పుష్పమాలీ కలిందాంగజాభేదనః శీరపాణిః మహాదంభిహా పౌండ్రమాన ప్రహారో శిరశ్ఛేదకః కాశీరాజ ప్రణాశీ మహాక్షౌహిణీ ధ్వంసకృచ్చక్రహస్తః పురీదీపకో రాక్షసీనాశకర్తా
अनन्तो महीध्रः फणीवानरारिः स्फुरद्गौरवर्णो महापद्मनेत्रः कुरुग्रामतिर्यग्गतौ गौरवार्थस्तुतः कौरवैः पारिबर्हीससाम्बः महावैभवी द्वारकेशो ह्यनेकश्चलन्नारदः श्रीप्रभादर्शकस्तु महर्षिस्तुतो ब्रह्मदेवः पुराणः सदा षोडश स्त्रीसहस्रस्थितश्च गृही लोकरक्षापरो लोकरीतिः प्रभुर्ह्युग्रसेनावृतो दुर्गयुक्तः तथा राजदूतस्तुतो बन्धभेत्ता स्थितो नारदः प्रस्तुतः पाण्डवार्थी नृपैर्मन्त्रकृत्युद्धवप्रीतिपूर्णो वृतः पुत्रपौत्रैः कुरुग्रामगन्ता घृणीधर्मराजस्तुतो भीमयुक्तः परानन्ददो मन्त्रकृद्धर्मजेन दिशाजिद्बली राजसूयार्थकारी जरासन्धः भीमसेनस्वरूपः तथा विप्ररूपो गदायुद्धकर्ता कृपालुर्महाबन्धनच्छेदकारी नृपैः संस्तुतो ह्यागतो धर्मगेहं द्विजैः संवृतो यज्ञसंहारकर्ता जनैः पूजितश्चैद्य दुर्वाक्षमश्च महामोहदोरेश्चिरश्छेदकारी महायज्ञशोभाकरश्चक्रवर्ती नृपानन्दकारी विहारी सुहारी सभासंवृतो मानहृत्कौरवस्य तथा शाल्वसंहारको यानहन्ता स भोजश्च वृष्णिर्मधुः शूरसेनो दशार्हो यदुर्ह्यन्धको लोकजिच्च द्युमन्मानः वर्मधृग्दिव्यशस्त्री स्वबोधः सदा रक्षको दैत्यहन्ता तथा दन्तवक्त्रप्रणाशी गधादृग्जगत्तीर्थयात्राकरः पद्महारः कुशीसूतहन्ता कृपाकृत्स्मृतीशो मलो बल्बलाङ्गप्रभाखण्डकारी तथा भीमदुर्योधनज्ञानदाता परो रोहिणी सौख्यदो रेवतीशः महादानकृद्विप्रदारिद्र्यः च सदा प्रेमयुक् श्रीसुदाम्नः सहायः तथा भार्गवक्षेत्रगन्ता स रामोऽथ सूर्यो परागश्रुतः सर्वदर्शी महासेनया च स्थितः स्नानयुक्तो महादानकृन्मित्रसम्मेलनार्थी तथा पाण्डवप्रीतिदः कुन्तिजार्थी विशालाक्षमोहप्रदः शान्तिदश्च वटे राधिका राधनो गोपिकाभिः सखी कोटिभिराधिका प्राणनाथः सखी मोहदावाग्निहा वैभवेश स्फुरत्कोटिकन्दर्पलीलाविशेषः सखी राधिका दुःखनाशी विलासी सखी मध्यगः शापः माधवीशः शतं वर्षविक्षेपहृन्नन्दपुत्रस्तथा नन्दवक्षो गतः शीतलाङ्गः यशोदाशुचः स्नानकृत् दुःखहन्ता सदा गोपिका नेत्रलग्नो व्रजेशः स्तुतो देवकी रोहिणीभ्यां सुरेन्द्रो रहो गोपिका ज्ञानदो मानदश्च तथा संस्तुतः पट्टराज्ञीभिराराद्धनी लक्ष्मणा प्राणनाथः सदा हि त्रिभिः षोडश स्त्रीसहस्रस्तुताङ्गः शुको व्यासदेवः सुमन्तुः सितश्च भरद्वाजको गौतमो ह्यासुरिः सद्वसिष्ठश्चतानन्द आद्यः स रामः मुनिः पर्वतो नारदो धौम्य इन्द्रो सितोत्रिर्विभाण्डः प्रचेताः कृपश्च कुमारः सनन्दस्तथा याज्ञवल्क्यः बुभुर्व्यङ्गिरा देवलः श्रीमृकण्डः मरीचीक्रतुश्चौर्वको लोमशश्च पुलस्त्यो भृगुर्ब्रह्मरातो वसिष्ठः नरश्चापि नारायणो दत्त एव तथा पाणिनिः पिङ्गलो भाष्यकारः
स कात्यायनो विप्रपातञ्जलिश्चाथ गर्गो गुरुर्गीष्पतिर्गौतमीशः मुनिर्जाबलिः कश्यपो गालवश्च द्विजः सौभरिश्चर्ष शृङ्गश्च कण्वः द्वितश्चैकतश्चापि जातोद्भवश्च घनः कर्दमस्यात्मजः कर्दमश्च तथा भार्गवः कौत्सकश्चारुणस्तु शुचिः पिप्पलादो मृकण्डस्य पुत्रः सपैलस्तथा जैमिनिः सत्सुमन्तुर्वरो गाङ्गलः स्फोटगेहः फलादः सदा पूजितो ब्राह्मणः सर्वरूपी मुनीशो महामोहनाशो मरः प्राक् मुनीशस्तुतः शौरिविज्ञानदाता महायज्ञकृत्या भृतस्नानपूज्यः सदा दक्षिणादो नृपैः पारिबर्ही व्रजानन्ददो द्वारिकागेहदर्शी महाज्ञानदो देवकी पुत्रदश्चासुरैः पूजितो हीन्द्रसेनादृतश्च सदा फाल्गुनप्रीतिकृत्सत्सु भद्रा विवाहे द्विपाश्रप्रदो मानयानः भुवं दर्शको मैथिलेन प्रयुक्तो द्विजेनाशुराज्ञा स्थितो ब्राह्मणैश्च कृती मैथिले लोकवेदोपदेशी सदा वेदवाक्यैः स्तुतः शेषशायी परीक्षावृतो ब्राह्मणैश्चामरेषु भृगुप्रार्थितो दैत्यः चेशरक्षी सखा चार्जुनस्यापि मानप्रहारी तथा विप्रपुत्रप्रदो धामगन्ता विहारस्थितो माधवीभिः कलाङ्गो महामोहदावाग्निदग्धाभिरामः यदुर्ह्युग्रसेनो नृपो क्रूर एव तथा चोद्धवः शूरसेनश्च शूरः हृदीकश्च सत्राजितश्चाप्रमेयो गदः सारणः सात्यकिर्देवभागः तथा मानसः सञ्जयः श्यामकश्च वृको वत्सको देवको भद्रसेनः नृपो जातशत्रुर्जयो माद्रिपुत्रोऽथ भीमः कृपो बुद्धिचक्षुश्च पाण्डुः तथा शन्तनुर्देवबाह्लीक एवाथ भूरिश्रवाश्चित्रवीर्यो विचित्रः शलश्चापि दुर्योधनः कर्ण एव सुभद्रासुतो विष्णुरातः प्रसिद्धः सुजन्मे जयः पाण्डवः कौरवश्च तथा सर्वतेजा हरिः सर्वरूपी व्रजं ह्यागतो राधया पूर्णदेवो वरो रासलीला परो दिव्यरूपी रथस्थो नवद्वीपखण्डप्रदर्शी महामानदो गोपजो विश्वरूपः स नन्दश्च नन्दो वृषो वल्लभेशः सुदामार्जुनः सौबलस्तोक एव स कृष्णो शुकः सद्विशालर्षभाख्यः सुतेजस्विकः कृष्णमित्रो वरूथः कुशेशो वनेशस्तु वृन्दावनेशस्तथा माथुरेशाधिपो गोकुलेशः सदा गोगणो गोपतिर्गोपिकेशोऽथ गोवर्धनो गोपतिः कन्यकेशः अनादिस्तु चात्मा हरिः पूरुषश्च परो निर्गुणो ज्योतिरूपो निरीहः सदा निर्विकारः प्रपञ्चात् परश्च ससत्यस्तु पूर्णः परेशस्तु सूक्ष्मः द्वारकायां तथा चाश्वमेधस्य कर्ता नृपेणापि पौत्रेण भूभारहर्ता पुनः श्रीव्रजे रासरङ्गस्य कर्ता हरिराधया गोपिकानां च भर्ता सदैकस्त्वनेकः प्रभापूरिताङ्गस्तथा योगमायाकरः कालजिच्च सुदृष्टिर्महत्तत्त्वरूपः प्रजातः सकूटस्थ आद्याङ्कुरो वृक्षरूपः विकारस्थितश्च ह्यहङ्कार एव सवैकारिकस्तैजसस्तामसश्च नमो दिक्समीरस्तु सूर्यः प्रचेतो शिवह्निश्च शक्रो ह्युपेन्द्रस्तु मित्रः श्रुतिस्त्वक्च दृघ्राणजिह्वाग्निरश्च भुजा मेढ्रकः पायुरङ्घ्रिः सचेष्टः
धरा व्योम वार्मारुतश्चैव तेजोऽथ रूपम् रसो गन्धशब्दस्पृशश्च सचित्तश्च बुद्धिर्विराट् कालरूपस्तथा वासुदेवो जगत्क्रुद्धताङ्गः तथाण्डे शयानः सशेषः सहस्रस्वरूपो रमानाथ आद्योऽवतारः सदा सर्गकृत्पद्मजः कर्मकर्ता तथा नाभिपद्मोद्भवो दिव्यवर्णः कविर्लोककृत्कालकृत् सूर्यरूपो निमेषो भवो वत्सरान्तो महीयान् तिथिर्वार नक्षत्र योगाश्च लग्नोऽथ मासो घटी च क्षणः काष्ठिका च मुहूर्तस्तु यामो ग्रहा यामिनी च दिनं चर्क्षमाला गतो देवपुत्रः कृतोद्वापरस्तु त्रितस्तत्कलिस्तु सहस्रं युगस्तत्र मन्वन्तरश्च लयः पालनं सत्कृतिस्तत्परार्धं सदोत्पत्तिकृद्व्यक्षरो ब्रह्मरूपः तथा रुद्रसर्गस्तु कौमारसर्गो मुनेः सर्गकृद्देव कृत्प्राकृतस्तु श्रुतिस्तु स्मृतिः स्तोत्रमेवं पुराणं धनुर्वेद इद्याथ गान्धर्ववेदः विधाता च नारायणः सत्कुमारो वराहस्तथा नारदो धर्मपुत्रः मुनिः कर्दमस्यात्मजो दत्त एव स यज्ञो मरो नाभिजः श्रीपृथुश्च सुमत्स्यश्च कूर्मश्च धन्वन्तरिश्च तथा मोहिनी नारसिंहः प्रतापी द्विजो वामनो रेणुकापुत्ररूपो मुनिर्व्यासदेवः श्रुतिस्तोत्रकर्ता धनुर्वेद भाग्रामचन्द्रावतारः ससीतापतिर्भारहृद्रावणारिः नृपः सेतुकृद्वानरेन्द्र प्रहारी महायज्ञकृद्राघवेन्द्रः प्रचण्डः बलः कृष्णचन्द्रस्तु कल्किः कलेशस्तु बुद्धः प्रसिद्धस्तु हंसस्तथाश्वः ऋषीन्द्रो जितो देव वैकुण्ठनाथो ह्यमूर्तिश्च मन्वन्तरस्यावतारः गजोद्धारणः श्रीमनुर्ब्रह्मपुत्रो नृपेन्द्रस्तु दुष्यन्तजोदानशीलः सदृष्टः श्रुतो भूत एवं भविष्यद्भवत्स्थावरो जङ्गमोऽल्पम् महच्च इति श्रीभुजङ्गप्रयातेन चोक्तम् हरेराधिकेशस्य नाम्नाम् सहस्रम् पठेद्भक्तियुक्तो द्विजः सर्वदा हि कृतार्थो भवेत् कृष्णचन्द्रस्वरूपः महापापराशिं भिनत्ति श्रुतं यत् सदा वैष्णवानां प्रियं मङ्गलं च इदं रासराकादिने चाश्विनस्य तथा कृष्णजन्माष्टमी मध्य एव तथा चैत्रमासस्य राकादिने वाथ भाद्रे च राधाष्टमी सद्दिने वा पठेद्भक्तियुक्तस्त्विदं पूजयित्वा चतुर्था सुमुक्तिं तनोति प्रशस्तः पठेत् कृष्णपुर्व्यां च वृन्दावने वा व्रजे गोकुले वापि वंशीवटे वा वटे वाक्षये वा तटे सूर्यपुत्र्याः स भक्तोऽथ गोलोकधाम प्रयाति भजेद्भक्तिभावाच्च सर्वत्र भूमौ हरिं कुत्र चानेन गेहे वने वा जहाति क्षणं नो हरिस्तं च भक्तं सुवस्यो भवेन्माधवः कृष्णचन्द्रः सदा गोपनीयं प्रयत्नेन भक्तैः प्रकाश्यं न नाम्नां सहस्रं हरेश्च न दातव्यमेवं कदा लम्पटाय इदं पुस्तकं यत्र गेहेऽपि तिष्ठेद्वसेद्राधिकानाथ आद्यस्तु तत्र तथा षड्गुणाः सिद्धयो द्वादशापि गुणैस्त्रिंशद्भिर्लक्षणैस्तु प्रयान्ति इति श्रीमद्गर्गसंहितायाम् अश्वमेधखण्डे श्रीकृष्णसहस्रनाम वर्णनं नाम 59तमोऽध्यायः दशमखण्डे अध्यायः सम्पूर्णम्।